भजे गोपाल रमणीय वेश भजे गोपाल Oh,
दीन दयाल।
Oh,
జనకీకాంత స్మరణ రామ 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 గావ రామ దేవ రామ గావ రామ గావ రామ గావ తద్గుణాన్యేవ గాయంత్యోనాత్మకారాని సస్మరుః పునఃపులిన కృష్ణ భావన సమవేత జహు కృష్ణం తదాగమన కాక్షిత జయ
पतितेतिकं जन्मना व्रज शयतयोरिराय शश्वदत्रगी दैतदृष्ट शरदु दाशये साधु जाते ससरसि जोदरा श्री मुषा दृशा विषजलाशया व्याल राक्षसा वर्ष मारुदाया वैद्युताटला खलु गोपिका नंदनो भवान अखिल देगिना अंतरात्म विश्वगुप्तये सकुदेवान्तकाम्बुजे रचिता भयो विष्णु दूर्यते चरणमीयुषां संस्रुतेर्भया कान्तकामरं शिरसि देगिनः श्रीकाग्रहम् जनार्दिगं वीरयोषितां निज जनस्मय ध्वंसनस्मिते भजते भवान् किंकरिष्मनो रुगाननं चारुदर्शय प्रणद देगिना पापकर्षनं त्रिनचरानुकं श्रीनिकेतनं ृचयम् मधुरया गिरा वल्गुवागया उदमनोज्ञया पुष्करे क्षणा तव कथामृतं तप्त जीवनौ कविभिरीडितौ कल्मषापहम् प्रकसितं प्रिय प्रेम वीक्षणौ विकरणं च ते ध्यानमङ्गलम् चलसि यत्र चारयन् पशु नलिन सुन्दरो नाथा ते पदम् दिनपरीक्षये नीलकुन्तलैः वनरुहाननं बिभ्रदावृतं गणरजस्वलं दर्शयन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्टुशुम्भितम् धरणिमण्डलं जयमापति तम चरणपङ्कजं शन्तमञ्चते रमणनस्तनेषु अर्पयादिगं सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्टुचुम्बितम् इतरराग विस्मारणं वृणा इतरवीरण ते अतरामृतम् अटति यद्भवा अन्निकाननं त्रिडियुगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जडमुदीक्षतां पक्ष्मकृदृशा पतिसुतान्वय भ्रातृबान्धवान् अतिविलङ्घते अनच्युता गता गतिविदस्तव उद्धीतमोचिता कितवयोषितः कस्य जेनिषि रकसि संविदम् कृच्छयोदयं प्रहसिताननं प्रेमवीक्षणं दुर्दुरश्रियो मुहुरधिस्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्यलं विश्वमङ्गलम् स्वजनगृद्धजां यन्निशोधनम् यत्ते सुजातचरणाम्बुरुगंस्तनेषु भीताशनैः प्रिया ददे मयि कर्कशेषु तेनाटविन्नटसि तद्यथ तेन किंस्वित् पूर्वादिभिर्भ्रमदिर्भवदायुषां नः इति गोप्यप्रगायन्त्यः प्रतपन्त्य च चित्रदाय मुहुः सुस्वरं राजन्ने
कृष्ण दर्शन लालसा कृष्ण दर्शन लालसा तासम वीर भूत सौरी स्मयम मरदर शक्ति साक्षात मन्मत मन्मत तमिलोक्यागतं प्रेष्टं प्रीतिगे बुद्धुल अतिशोभला उत्तस्तु गुर्युगपत् सर्वाः तन्म कृष्णस्य मुखलावण्यं सुदां नयन भजने महापीय पापीय नद्रुप्यं संतगाय तचरणौ I'm not afraid of the dark.
दास बिहारी लाल जय। पंडरीनाथ महाराज की जय। धन्य धन्य है नगर Oh।
भल पंडरीनाथ महाराज की जय। सुंदर ते ध्यान भाई मारो जब मारो प्रिय
गोब्राह्मणेभ्यः शुभमस्तु।